भूषितम् रक्ताङ्गरागशोभाढ्यम् शोणापुच्छम् कपीश्वरम् दिनेशरूपभक्षकम् समस्तभक्तरक्षकम् सुकण्ठकार्यसाधकम् विपक्षपक्षबाधकम् समुद्रपारगामिनम् नमामि सिद्धकामिनम् सुशङ्कितम् सुकण्ठभुक्तवान् हि योहितम् वचस्त्वमाशु धैर्यमाश्रयात्रवो भयम् कदापिनम् इति प्लवङ्गनाथ भाषितम् निशम्य वानराधिनाथ आपशम् तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासु युग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवम् करोत्वरम् सुशब्दशास्त्रपारगम् विलोक्य रामचन्द्रमा कपीशनाथ सेवकम् समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणम् प्रति प्रलम्बबाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधक प्रभुः प्रचण्डवेगधारिणम् नगेन्द्रगर्वहारिणम् फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृद्विदेहजातितापहृत् सुकण्ठकार्यसाधकम् नमामि यातुधतकम् नमामि पुष्पमौलिनम् सुवर्णवर्णधारिणम् गदायुधेन भूषितम् किरीटकुण्डलान्वितम् सुपुच्छगुच्छतुच्छलङ्कदाहकम् सुनायकम् विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकम् नमामि लक्ष्मणप्रियम् दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकम् विदेहजातिशोकतापहारिणम् प्रहारिणम् सुसूक्ष्मरूपधारिणम् नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वतात्मया कृता महासहायतायया वयोर्हितम् यभूत्स्वकृत्यतः सुकण्ठापटारकाम् रघुत्तमो विदेहजाम् निपात्यवालिनम् प्रभुस्ततो दशाननम् खलम् इमम् सवम् कुजेनियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवङ्गराज सत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयम् भवेत् कदापि तस्य नुस्त्विहम् नेत्राङ्गनन्दधरणी वत्सरेणङ्गवासरे लोकेश्वराख्य भट्टेन हनुमत्ताण्डवम् कृतम् वन्दे सिन्दूरवर्णाभम् लोहिताम्बरभूषितम् रक्ताङ्गरागशोभाढ्यम् शोणापुच्छम् कपीश्वरम् भजे समीरनन्दनम् सुभक्तचित्तरञ्जनम् दिनेशरूपभक्षकम् समस्तभक्तरक्षकम् सुकण्ठकार्यसाधकम् विपक्षपक्षबाधकम् समुद्रपारगामिनम् नमामि सिद्धकामिनम् सुशङ्कितम् सुकण्ठभुक्तवान् हि योहितम् वचस्त्वमाशु धैर्यमाश्रयात्रवो भयम् कदापिनम् इति प्लवङ्गनाथ भाषितम् निशम्य वानराधिनाथ आपशम् तदा स रामदूत आश्रयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासु युग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवम् करोत्वरम् सुशब्दशास्त्रपारगम् विलोक्य रामचन्द्र